ब्रह्मवैवर्त पुराणं गणेशकण्डः एकोनविंशोऽध्यायः विघ्नकारणकथनम्। नारद उवाच, किं स्तोत्रं कवचं नाथ ब्रह्मणा लोकसाक्षिणा दानवाभ्यां पुरा दत्तं सूर्यस्य परमात्मनः, किं वा पूजा विधानं वा कं मन्त्रं व्याधिनाशनम्। सर्वं चास्य महाभाग तन्मे त्वं वक्तुमर्हसि। सूत उवाच, नारदस्य वच श्रुत्वा भगवान् करुणानिधिः स्तोत्रं च कवचं मन्त्रमोचे तत्पूजनक्रमम्। नारायण उवाच, शृणु नारद वक्ष्यामि सूर्यपूजाभिधे क्रमम्। स्तोत्रं च कवचं सर्वं पापव्याधिविमोचकम्। सुमालिमालिनौ दैत्यो व्याधिग्रस्तो बभूवतुः, विधिं स स्मरतु स्तोतुं शिवमन्त्रप्रदायकम्। ब्रह्मा गत्वा च वैकुण्ठं पप्रच्च कमलापतिं, शिवं तत्रैव सम्पश्यन् वसन्तं हरिसन्निधो। ब्रह्मोवाच, सुमालिमालिनौ दैत्यो व्याधिग्रस्तो बभूवतुः, कव्योपायो वद हरे तयोर्व्याधिविनाशने। विष्णुरुवाच, कृत्वा सूर्यस्य सेवां च पुष्करे पूर्णवत्सरम्, व्याधिहन्तुर्मदंशस्य तौ च मुक्तौ भविष्यतः। शङ्कर उवाच, सूर्यस्तोत्रं च कवचं मन्त्रं कल्पतरुं परं, देहिताभ्यां जगत्कान्त व्याधिहन्तुर्मात्मनः। आवां सम्पत्प्रदातारो सर्वदातां हरि स्वयं, व्याधिहन्ताद्यनकरो यस्य यो विषयो विधे। तयोरणोमते प्राप्य ययो दैत्यगृहं विधिः, तदा प्रणम्यतं दृष्ट्वा तस्मै दधतोरासनम्। सावुवाच, स्वयं ब्रह्मा रोगग्रस्तो दयानिधिः, स्तब्धावाहाररहितो भूय दुर्गन्धसंयुतो। ब्रह्मोवाच, गृहीत्वा कवचं स्तोत्रं मन्त्रं पूजाविधिक्रमम्, गत्वा हि पुष्करं वत्सो भजत प्रणतो रविम्। सावचतुः, भजावक्येन विधिना केन मन्त्रेण वा विधे, किं स्तोत्रं कवचं किं वा तदा वाभ्यां वदाधुना। ब्रह्मोवाच, कृत्वा त्रिकालं स्नानं च मन्त्रेणानेन भास्करं, संसेव्य भास्करं भक्त्या निरजौ च भविष्यथ। ॐ ह्रीं नमो भगवते सूर्याय परमात्मने स्वाहेत्यनेन
येन मन्त्रेण सावधानं दिवाकरम् सम्पूज्य दत्त्वा भक्त्या वै चोपहारांस्तु षोडश एवं संवत्सरं यावत् ध्रुवमुक्तो भविष्यतः अपूर्वं कवचं तस्य युवाभ्यां प्रदधाम्यहम् यद्दत्तं गुरुणा पूर्वम् इन्द्राय प्रीतिपूर्वकम् सत्सहस्रभगाङ्गाय शापेन गौतमस्य च अहल्याहरणेनैव पापयुक्ताय सङ्कटे बृहस्पतिरुवाच इन्द्रशृणु प्रवक्ष्यामि कवचं परमद्भुतं यद्धृत्वा मुनयः पूता जीवन्मुक्ताश्च भारते कवचं बिभ्रतो व्याधिर्न भिया याति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः शुद्धाय गुरुभक्ताय स्वशिष्याय प्रकाशये खलाय परशिष्याय दत्त्वा मृत्युमवाप्नुयात् जगद्विलक्षणस्यास्य कवचस्य प्रजापतिः ऋषिश्चन्दश्च गायत्री देवो दिनकरस्वयम् व्याधिप्रणाशे सौन्दर्ये विनियोगप्रकीर्तितः सद्यो रोगहरं सारं सर्वपापप्रणाशनम् ॐ क्लीं ह्रीं श्रीं श्रीसूर्याय स्वाहा मे पातु मस्तकम् अष्टादशाक्षरो मन्त्रः कपालं मे तदावतु ॐ ह्रीं ह्रीं श्रीं श्रीं सूर्याय स्वाहा मे पातु नासिकां चक्षुर्मे पातु सूर्यश्च तारकं च विकर्तनः भास्करो मे धरं पातु दन्तान् दिनकरः सदा प्रचण्ड पातु गण्डं मे मार्तण्डकर्णमेव च मिहिरश्च सदा स्कन्धे जङ्घे पोषा सदावतु वक्षपातु रविशश्वन्नाभिः सूर्य स्वयं सदा कङ्कालं मे सदा पातु सर्वदेव नमस्कृतः कर्णौ पातु सदा ब्रह्मः पातु पादौ प्रभाकरः विभाकरो मे सर्वाङ्गं पातु सन्ततमीश्वरः इति ते कथितं वत्स कवचं सुमनोहरं जगद्विलक्षणं नाम त्रिजगत्सु सुदुर्लभम् पुरा दत्तं च मनवे पुलस्येन तु पुष्करे मया दत्तं च तुभ्यं तद्यस्मै कस्मै न देहि भोः व्याधितो मुच्यसे त्वं च कवचस्य प्रसादतः भवानरोगी श्रीमांश्च भविष्यति न संशयः लक्षवर्ष हविष्येण यत्फलं लभते नरः तत्फलं लभते नूनं कवचस्यास्य धारणात् इदं कवचमज्ञात्वा यो मूढो भास्करं यजेत् दशलक्षप्रजप्तोऽपि मन्त्रसिद्धिर्न जायते ब्रह्मोवाच
ध्रुत्वेदं कवचं वत्सो कृत्वा च सवनं रवेः युवां व्याधि विनिर्मुक्तो निश्चितं तु भविष्यथ सवनं सामवेदोक्तं सूर्यस्य व्याधिमोचनम् सर्वपापहरं सारं धनारोग्यकरं परम् ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपं सनातनं स्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकम् त्रैलोक्यलोचनं लोकनाथं पापविमोचनम् तपसां फलदातारं दुःखदं पापिनां सदा कर्माणुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपं अरूपं कर्मबीजकम् ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकम् व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदम् सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरम् शश्वत्रसहरं पश्चात्रसदं सर्वसिद्धिदम् सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं सवराजमिमं प्रोक्तं गुह्याद्गुह्यत्तरं परम् त्रिसन्ध्यं यः पठेन्नित्यं ध्याधिव्यः स प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगशोकभयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवम् महाकुष्ठे च गलितो चक्षुर्हीनो महावृणी यक्ष्मग्रस्तो महाशूले नानाव्याधियुतोऽपि वा मासं कृत्वा हविष्यान्नं श्रुत्वा तोमुच्यते ध्रुवम् स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजत सुतो इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा सौनिषेव्य दिनेशं तं मेरुजो सम्बभूवतुः इत्येवं कथितं वत्स किं भूय श्रोतुमिच्छसि सर्वविघ्नहरं सारं विघ्नेशं विघ्ननाशनं स्तोत्रेणानेन तं स्तुत्वा मुच्यते नात्र संशयः इति श्रीब्रह्मवैवर्तमापुराणे गणपतिखण्डे नारदनारायणसंवादे विघ्नकारणकथनं नामैकोनविंशोऽध्यायः।